We will now shift to the next program of next session of Sri Sadashiv Bhatt's rendition of Saundarya Lahari based on Hindustani Ragas. Sri Sadashiv Bhatt has a degree in computer sciences and he is also currently under the tutelage of Master Yog Kirana Gwalior Gharana Pandit M.P. Hegde. Apart from Hindustani classical music, he is well versed in the light classical varieties, ghazals, bhajans, and abhangas, bhavgits, etc. Manth and Baithak is the unique concept propagating Hindustani classical music conceptualized by Sadashiv Bhatt and has gained tremendous applause from the music loving community. As a co-founder of Unnati School of Music, he wishes to train Indian classical music to the interested people. Can you please start the video of Sadashiv Bhatt, please? Namaste everyone, this is Sadashiv Bhatt from Bangalore. I feel honored and blessed to be a part of this wonderful Shankara Panchami celebration. I thank Advaita Academy for giving me this wonderful opportunity to present our musical performance. I'll be singing a few shlokas of Saundarya Lahari based on Hindustani classical ragas. In this lockdown period, we tried our best to give out a good performance. I thank my friend Niranjan who helped me with the flute, and Mr. Parshuram who helped me with the keyboard, and Mr. Praveen who helped me with the sitar. So we tried our best, and once again I thank Advaita Academy for their wonderful work towards our culture and heritage. And once again, namaste, thank you. लौहित्य निर्जित जपा कुसुमानुरागा पाशांकुशौ धनुरिषु नपि धारयन्ति ताम्रेक्षणामरुणमान्य विशेषभूषा मुखीं त्रिपुरां नमामि शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलस्पन्दितुमपि अतस्त्वामाराध्यां हरिहर विरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति तनीयां संपांसुं तव चरणपङ्केरुहभवं विरिञ्चिः सञ्चिन्वन् विरचयति लोकान् विकलम् वहत्येनं शौरिः कथमपि सहस्रेण शिरसा हरस्संशुभ्यैनं भजति भसितो धूलनविधिम् अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जडानां चैतन्यस्तबकमकरन्दश्रुतिझरी
दरिद्राणां चिन्तामणिगुणनिका जन्मजलधौ निमग्नानां दंष्ट्रामुररिपुवराहस्य भवति त्वदन्यः पाणिभ्यामभयवरदो दैवतगणः त्वमेकानैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुणौ हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत् स्मरोऽपि त्वां नत्वा रतिनयनलेहेन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महता धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपा अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते वणत्काञ्चीदामा करिकलभकुम्भस्तननता परीक्षीणा मध्ये परिणतशर चन्द्रवदना धनुर्बाणान् पाशं श्रृणिमपि दधाना करतलैः पुरस्तादास्तान्नः पुरमथितुराहो पुरुषिका विटपिवाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्ता मणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलया भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकला स सत्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगा किरणनिकुरुम्बामृतरसम् हृदित्वा
ते हिमकरशिलामूर्तिमिवयः ससर्पाणां दर्पं शमयति शकुन्ताधिपैव ज्वरप्लुष्टां दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनशशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यां हृदि तमलमायेन मनसा पश्यन्तो दधति परमाह्लादलहरी भवानि त्वं दासे मयि वितर दृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजित पदा वामं वपुर परितृप्तेन मनसा शरीरार्धं शंभोर परमपि शंकेरतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनम् चाभ्यामानं ब्रह्म कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीश स्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयो त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोत्वहनमणिपीठस्य निकटे हेते शश्वन्मुकुलितकरोत्तं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशङ्केनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ
जपो जल्प शिल्पम सकलमपि मुद्रा विरचना गति प्रादक्षिण्यक्रमणमशनाद्याहुतिविधि प्रणाम संवेश सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणी विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यत्क्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननिताटङ्कमहिमा जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितम् किरीटन्ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरणशबलं चन्द्रशकलं धनुःशौनासीरं किमिति न निबध्नातिधिषणा धुनोदुत्थान्तं नः तुलितदलितेन्दीवरवनम् स्निग्धश्लक्ष्णं चिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये वलमथनवाटे विटपिना क्षेमं नः तव वदनसौन्दर्यलहरे वरीवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरद्विषां बृन्दैर्वन्दीकृतमिव नवेनार्ककिरणम् स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारुह्यद्रुह्यत्यवनिरथमर्गेन्दुचरणम् महावीरो मारः प्रमथपतये सज्जितवते
सरस्वत्या सूक्तिरमृतलहरी कौशलहरी पिबन्त्या शर्वाणि श्रवणचुलुकाभ्याम विरलम् चमत्कार श्लाघाचलित शिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवजनमाचष्ट इव ते असौ नासा वंशस्तु हिनगिरिवंशध्वजपटे त्वदीयो निदीयः फलतु फलमस्माकमुचितम् वहत्यन्तर्मुक्ता शिशिरकरनिश्वासगलितम् समृद्ध्यायत्तासां बहिरपि च मुक्ता मणिधरः प्रकृत्या रक्तायास्तव सुदतिदन्तच्छदरुचेः वक्षे सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्ब प्रतिफलन रागादरुणितम् तुला मध्यारोढुं कथमिव न लज्जेत कलया स्मितज्योत्स्ना जालं तव वदनचन्द्रस्य विवदाम् चकोराणामासीदतिरसतया चञ्चुजडिमा अतस्ते शीतांशोरमृतलहरीमाम्लरुचयः स्वच्छन्दं निशि निशि भृशं काञ्जिकधिया अविश्रान्तं पत्युर्गुणगणकथाम्रेडनजपा जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनाया स्फटिकदृशदच्छच्च विमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यानपहृतशिरस्त्रैः कवचिभिः तैश्चण्डांश त्रिपुरहर निर्माल्य विमुखैः विशाखेन्द्रोपेन्द्रैः शशि विशद कर्पूरशकलाः विलीयन्ते मातस्तव वदनताम्बूलकबलाः गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने तदीयैर्माधुर्यैरपलपिततन्त्री कलरवा निभृतम्
विसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो नमन्मूर्तेर्नारी तिलकशनकैस्त्रुट्यत इव चिरन्ते मध्यस्य त्रुटिततटिनीतीरतरुणा समावस्थास्थेम्नो भवतु कुशलं शैलतनये कुचौ सद्यस्विद्यत्तटघटितकूर्पासभिदुरौ कशन्तौ दोर्मूले कनककलशाभौ कलयता तवत्रातुम्भङ्गादलमिति वलग्नन्तनुभुवा त्रिधा नद्धं देवि त्रिवलिलवलीवल्लिभिरिव क्षितिधरपतिः पार्वतीनिजान्नितम्बादाच्छिद्य द्वैहरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमती नितम्ब प्राग्भारस्थगयति लघुत्वं नयति च कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्याः को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सतीनाम चरमे कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनया त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसम् पिबेयं विद्यार्थी तव चरण निर्णे जनजलम् प्रकृत्या मूकानामपि च कविता कारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसता पत्नो विहरते रते पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरञ्जीवन्नेव क्षपित पशुपाशौ व्यतिकरः परानन्दाभिख्यं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिर्दिवसकरनीराजनविधिः
सूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणम् त्वदीयाभिर्वाग्भिस्तव जननि वाचा स्तुतिरियम्। That was an excellent performance by Sadashiv Bhatji. We thank you very much for his mellifluous performance, and thank you all for attending this particular session by him. The next session is at 6 a.m. tomorrow morning, Indian Standard Time, on Understanding the Cause and Effect in the Light of Shankara's Ghatabhashya by Jayashankar Narayanan, followed by a Sanskrit video of Sri Vidya Parampara of Adi Shankaracharya by Vidwan Gajanan Bhatji. Hope to see you back all there tomorrow morning. Gurubhyo Namaha.